श्रीगुरुभ्यो नमः। श्रीसूर्यसहस्रनामावली। ॐ विश्वविदे नमः। ॐ विश्वजिते नमः। ॐ विश्वकर्त्रे नमः। ॐ विश्वात्मने नमः। ॐ विश्वतोमुखाय नमः। ॐ विश्वेश्वराय नमः। ॐ विश्वयोनये नमः। ॐ नियतात्मने नमः। ॐ जितेन्द्रियाय नमः। ॐ कालाश्रयाय नमः। ॐ कालकर्त्रे नमः। ॐ कालघ्ने नमः। ॐ कालनाशनाय नमः। ॐ महायोगिने नमः। ॐ महासिद्धये नमः। ॐ महात्मने नमः। ॐ महाबलाय नमः। ॐ प्रभवे नमः। ॐ विभवे नमः। ॐ भूतनाथाय नमः। ॐ भूतात्मने नमः। ॐ भुवनेश्वराय नमः। ॐ भूतभव्याय नमः। ॐ भावितात्मने नमः। ॐ भूतान्तःकरणाय नमः। ॐ शिवाय नमः। ॐ शरण्याय नमः। ॐ कमलानन्दाय नमः। ॐ नन्दनाय नमः। ॐ नन्दवर्धनाय नमः। ॐ वरेण्याय नमः। ॐ वरदाय नमः। ॐ योगिने नमः। ॐ सुसंयुक्ताय नमः। ॐ प्रकाशकाय नमः। ॐ प्राप्तयानाय नमः। ॐ परप्राणाय नमः। ॐ पूतात्मने नमः। ॐ प्रियताय नमः। ॐ प्रियाय नमः। ॐ नयाय नमः। ॐ सहस्रपादे नमः। ॐ साधवे नमः। ॐ दिव्यकुण्डलमण्डिताय नमः। ॐ अव्यङ्गधारिणे नमः। ॐ धीरात्मने नमः। ॐ सवित्रे नमः। ॐ वायुवाहनाय नमः। ॐ समाहितमतये नमः। ॐ दात्रे नमः। ॐ विधात्रे नमः। ॐ कृतमङ्गलाय नमः। ॐ कपर्दिने नमः। ॐ कल्पपादे नमः। ॐ रुद्राय नमः। ॐ सुमनाय नमः। ॐ धर्मवत्सलाय नमः। ॐ समायुक्ताय नमः। ॐ विमुक्तात्मने नमः। ॐ कृतात्मने नमः। ॐ कृतिनां वराय नमः। ॐ अविचिन्त्यवपुषे नमः। ॐ श्रेष्ठाय नमः। ॐ महायोगिने नमः। ॐ महेश्वराय नमः। ॐ कान्ताय नमः। ॐ कामारये नमः। ॐ आदित्याय नमः। ॐ नियतात्मने नमः। ॐ निराकुलाय नमः। ॐ कामाय नमः। ॐ कारुणिकाय नमः। ॐ कर्त्रे नमः। ॐ कमलाकरबोधनाय नमः। ॐ सप्तसप्तये नमः। ॐ अचिन्त्यात्मने नमः। ॐ महाकारुणिकोत्तमाय नमः। ॐ सञ्जीवनाय नमः। ॐ जीवनाथाय नमः। ॐ जयाय नमः। ॐ जीवाय नमः। ॐ जगत्पतये नमः। ॐ अयुक्ताय नमः। ॐ विश्वनिलयाय नमः। ॐ संविभागिने नमः। ॐ वृषध्वजाय नमः। ॐ वृषाकपये नमः। ॐ कल्पकर्त्रे नमः। ॐ कल्पान्तकरणाय नमः। ॐ रवये नमः। ॐ एकचक्ररथाय नमः। ॐ मौनिने नमः। ॐ सुरधाय नमः। ॐ रथिनाम्बराय नमः। ॐ सक्रोधनाय नमः। ॐ रश्मिमालिने नमः। ॐ तेजोरासये नमः। ॐ विभावसवे नमः। ॐ दिव्यकृते नमः। ॐ दिनकृते नमः। ॐ देवाय नमः। ॐ देवदेवाय नमः। ॐ दिवस्पतये नमः। ॐ दीननाथाय नमः। ॐ हराय नमः। ॐ होत्रे नमः। ॐ दिव्यबाहवे नमः। ॐ दिवाकराय नमः। ॐ यज्ञाय नमः। ॐ यज्ञपतये नमः। ॐ पूष्णे नमः। ॐ स्वर्णरेतसे नमः। ॐ परावराय नमः। ॐ परापरज्ञाय नमः। ॐ तरणये नमः। ॐ अंशुमालिने नमः। ॐ मनोहराय नमः। ॐ प्राज्ञाय नमः। ॐ प्राज्ञपतये नमः। ॐ सूर्याय नमः। ॐ सवित्रे नमः। ॐ विष्णवे नमः। ॐ अंशुमते नमः। ॐ सदागतये नमः। ॐ गन्धवहाय नमः। ॐ विहिताय नमः। ॐ विधये नमः। ॐ आशुगाय नमः। ॐ पतङ्गाय नमः। ॐ पतगाय नमः। ॐ स्थाणवे नमः। ॐ विहङ्गाय नमः। ॐ विहगाय नमः। ॐ वराय नमः। ॐ हर्यस्वाय नमः। ॐ हरितास्वाय नमः। ॐ हरिदस्वाय नमः। ॐ जगत्प्रियाय नमः। ॐ त्र्यम्बकाय नमः। ॐ सर्वदमनाय नमः। ॐ भावितात्मने नमः। ॐ भिषग्वराय नमः। ॐ आलोककृते नमः। ॐ लोकनाथाय नमः। ॐ लोकालोकनमस्कृताय नमः। ॐ कालाय नमः। ॐ कल्पान्तकाय नमः। ॐ वह्नये नमः। ॐ तपनाय नमः। ॐ सम्प्रतापनाय नमः। ॐ विलोचनाय नमः। ॐ विरूपाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ पुरन्दराय नमः। ॐ सहस्ररश्मये नमः। ॐ मिहिराय नमः। ॐ विविधाम्बरभूषणाय नमः। ॐ खगाय नमः। ॐ प्रतर्दनाय नमः। ॐ धन्याय नमः। ॐ हयगाय नमः। ॐ वाग्विशारदाय नमः। ॐ श्रीमते नमः। ॐ असिसिराय नमः। ॐ वाग्मिने नमः। ॐ श्रीपतये नमः। ॐ श्रीनिकेताय नमः। ॐ श्रीकण्ठाय नमः। ॐ श्रीधराय नमः। ॐ श्रीमते नमः। ॐ श्रीनिवासाय नमः। ॐ वसुप्रदाय नमः। ॐ कामचारिणे नमः। ॐ महामायाय नमः। ॐ महोग्राय नमः। ॐ अविदितामयाय नमः। ॐ तीर्थक्रियावते नमः। ॐ सुनयाय नमः। ॐ विभक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ कीर्तये नमः। ॐ कीर्तिकराय नमः। ॐ नित्याय नमः। ॐ कुण्डलिने नमः। ॐ कवचिने नमः। ॐ रथिने नमः। ॐ हिरण्यरेतसे नमः। ॐ सप्ताश्वाय नमः। ॐ प्रयतात्मने नमः। ॐ परन्तपाय नमः। ॐ बुद्धिमते नमः। ॐ अमरश्रेष्ठाय नमः। ॐ रोचिष्णवे नमः। ॐ पाकशासनाय नमः। ॐ समुद्राय नमः। ॐ धनदाय नमः। ॐ धात्रे नमः। ॐ मान्धात्रे नमः। ॐ कस्मलापहाय नमः। ॐ तमोघ्नाय नमः। ॐ द्वान्तघ्ने नमः। ॐ वह्नये नमः। ॐ होत्रे नमः। ॐ अन्तःकरणाय नमः। ॐ गुहाय नमः। ॐ पशुमते नमः। ॐ प्रयतानन्दाय नमः। ॐ भूतेशाय नमः। ॐ श्रीमताम्बराय नमः। ॐ नित्याय नमः। ॐ अदिताय नमः। ॐ नित्यरथाय नमः। ॐ सुरेशाय नमः। ॐ सुरपूजिताय नमः। ॐ अजिताय नमः। ॐ विजिताय नमः। ॐ जेत्रे नमः। ॐ जङ्गमस्थावरात्मकाय नमः। ॐ जीवानन्दाय नमः। ॐ नित्यगामिने नमः। ॐ विजेत्रे नमः। ॐ विजयप्रदाय नमः। ॐ पर्जन्याय नमः। ॐ अग्नये नमः। ॐ स्थितये नमः। ॐ स्थेयाय नमः। ॐ स्थविराय नमः। ॐ निरञ्जनाय नमः। ॐ प्रद्योतनाय नमः। ॐ रथारूढाय नमः। ॐ सर्वलोकप्रकाशकाय नमः। ॐ ध्रुवाय नमः। ॐ मेषिने नमः। ॐ महावीर्याय नमः। ॐ हंसाय नमः। ॐ संसारतारकाय नमः। ॐ सृष्टिकर्त्रे नमः। ॐ क्रियाहेतवे नमः। ॐ मार्ताण्डाय नमः। ॐ मरुताम्पतये नमः। ॐ मरुत्वते नमः। ॐ दहनाय नमः। ॐ त्वष्ट्रे नमः। ॐ भगाय नमः। ॐ भर्गाय नमः। ॐ अद्यम्ने नमः। ॐ कपये नमः। ॐ वरुणेशाय नमः। ॐ जगन्नाथाय नमः। ॐ कृतकृत्याय नमः। ॐ सुलोचनाय नमः। ॐ विवस्वते नमः। ॐ भानुमते नमः। ॐ कार्याय नमः। ॐ कारणाय नमः। ॐ तेजसां निधये नमः। ॐ असङ्गगामिने नमः। ॐ त्रिग्मांसवे नमः। ॐ धर्मांसवे नमः। ॐ दीप्तदीधितये नमः। ॐ सहस्रदीधितये नमः। ॐ ब्रध्नाय नमः। ॐ सहस्रांसवे नमः। ॐ दिवाकराय नमः। ॐ गभस्तिमते नमः। ॐ दीधितिमते नमः। ॐ स्रग्विणे नमः। ॐ मणिकुलद्युतये नमः। ॐ भास्कराय नमः। ॐ सुरकार्यज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ तीक्ष्णदीधितये नमः। ॐ सुरज्येष्ठाय नमः। ॐ सुरपतये नमः। ॐ बहुज्ञाय नमः। ॐ वचसाम्पतये नमः। ॐ तेजोनिधये नमः। ॐ बृहत्तेजसे नमः। ॐ बृहत्कीर्तये नमः। ॐ बृहस्पतये नमः। ॐ अहिमते नमः। ॐ ऊर्जिताय नमः। ॐ धीमते नमः। ॐ आमुक्ताय नमः। ॐ कीर्तिवर्धनाय नमः। ॐ महावैद्याय नमः। ॐ गणपतये नमः। ॐ धनेशाय नमः। ॐ गणनायकाय नमः। ॐ तीव्रप्रतापनाय नमः। ॐ तापिने नमः। ॐ तापनाय नमः। ॐ विश्वतापनाय नमः। ॐ कार्तस्वराय नमः। ॐ हृषीकेशाय नमः। ॐ पद्मानन्दाय नमः। ॐ अतिनन्दिताय नमः। ॐ पद्मनाभाय नमः। ॐ अमृताहाराय नमः। ॐ स्थितिमते नमः। ॐ केतुमते नमः। ॐ नभसे नमः। ॐ अनाद्यन्ताय नमः। ॐ अच्युताय नमः। ॐ विश्वाय नमः। ॐ विश्वामित्राय नमः। ॐ घृणये नमः। ॐ विराजे नमः। ॐ आमुक्तकवचाय नमः। ॐ वाग्मिने नमः। ॐ कञ्चुकिने नमः। ॐ विश्वभावनाय नमः। ॐ अनिमित्तगतये नमः। ॐ श्रेष्ठाय नमः। ॐ शरण्याय नमः। ॐ सर्वतोमुखाय नमः। ॐ विगाहिने नमः। ॐ वेणुरसहाय नमः। ॐ समायुक्ताय नमः। ॐ समाक्रतवे नमः। ॐ धर्मकेतवे नमः। ॐ धर्मरतये नमः। ॐ संहर्त्रे नमः। ॐ संयमाय नमः। ॐ यमाय नमः। ॐ प्रणतार्तिहराय नमः। ॐ वायवे नमः। ॐ सिद्धकार्याय नमः। ॐ जनेश्वराय नमः। ॐ नभसे नमः। ॐ विगाहनाय नमः। ॐ सत्याय नमः। ॐ सवित्रे नमः। ॐ आत्मने नमः। ॐ मनोहराय नमः। ॐ हारिणे नमः। ॐ हरये नमः। ॐ वायवे नमः। ॐ ऋतवे नमः। ॐ कालानलद्युतये नमः। ॐ सुखसेव्याय नमः। ॐ महातेजसे नमः। ॐ जगतामेककारणाय नमः। ॐ महेन्द्राय नमः। ॐ विष्टुताय नमः। ॐ स्तोत्राय नमः। ॐ स्तुतिहेतवे नमः। ॐ प्रभाकराय नमः। ॐ सहस्रकराय नमः। ॐ आयुष्मते नमः। ॐ अरोषाय नमः। ॐ सुखदाय नमः। ॐ सुखिने नमः। ॐ व्याधिघ्ने नमः। ॐ सुखदाय नमः। ॐ सौख्याय नमः। ॐ कल्याणाय नमः। ॐ कलताम्बराय नमः। ॐ आरोग्यकारणाय नमः। ॐ सिद्धये नमः। ॐ वृद्धये नमः। ॐ वृद्धये नमः। ॐ बृहस्पतये नमः। ॐ हिरण्यरेतसे नमः। ॐ आरोग्याय नमः। ॐ विदुषे नमः। ॐ रत्नाय नमः। ॐ बुधाय नमः। ॐ महते नमः। ॐ प्राणवते नमः। ॐ धृतिमते नमः। ॐ घर्माय नमः। ॐ घर्मकर्त्रे नमः। ॐ रुचिप्रदाय नमः। ॐ सर्वप्रियाय नमः। ॐ सर्वसहाय नमः। ॐ सर्वशत्रुविनाशनाय नमः। ॐ प्रांसवे नमः। ॐ विद्योतनाय नमः। ॐ द्योताय नमः। ॐ सहस्रकिरणाय नमः। ॐ कृतिने नमः। ॐ केयूरिणे नमः। ॐ भूषणोद्भासिने नमः। ॐ भासिताय नमः। ॐ भासनाय नमः। ॐ अनलाय नमः। ॐ शरण्यार्तिहराय नमः। ॐ होत्रे नमः। ॐ खद्योताय नमः। ॐ खगसत्तमाय नमः। ॐ सर्वद्योताय नमः। ॐ भवद्योताय नमः। ॐ सर्वद्युतिकराय नमः। ॐ मताय नमः। ॐ कल्याणाय नमः। ॐ कल्याणकराय नमः। ॐ कल्याय नमः। ॐ कल्यकराय नमः। ॐ कवये नमः। ॐ कल्याणकृते नमः। ॐ कल्यवपवे नमः। ॐ सर्वकल्याणभाजनाय नमः। ॐ शान्तिप्रियाय नमः। ॐ प्रसन्नात्मने नमः। ॐ प्रशान्ताय नमः। ॐ प्रशमप्रियाय नमः। ॐ उदारकर्मणे नमः। ॐ सुनयाय नमः। ॐ सुवर्चसे नमः। ॐ वर्चसोज्ज्वलाय नमः। ॐ वर्चस्विने नमः। ॐ वर्चसामीशाय नमः। ॐ त्रैलोक्येशाय नमः। ॐ वशानुगाय नमः। ॐ तेजस्विने नमः। ॐ सुयसये नमः। ॐ वर्ष्मिणे नमः। ॐ वर्णाध्यक्षाय नमः। ॐ बलिप्रियाय नमः। ॐ यशस्विने नमः। ॐ तेजोनिलयाय नमः। ॐ तेजस्विने नमः। ॐ प्रकृतिस्थिताय नमः। ॐ आकाशगाय नमः। ॐ शीघ्रपतये नमः। ॐ आशुगाय नमः। ॐ गतिमते नमः। ॐ खगाय नमः। ॐ गोपतये नमः। ॐ ग्रहदेवेशाय नमः। ॐ गोमते नमः। ॐ एकाय नमः। ॐ प्रभञ्जनाय नमः। ॐ जनित्रे नमः। ॐ प्रजनाय नमः। ॐ जीवाय नमः। ॐ दीपाय नमः। ॐ सर्वप्रकाशकाय नमः। ॐ सर्वसाक्षिणे नमः। ॐ योगनित्याय नमः। ॐ नभस्वते नमः। ॐ असुरान्तकाय नमः। ॐ रक्षोघ्नाय नमः। ॐ विघ्नशमनाय नमः। ॐ किरीटिने नमः। ॐ सुमनःप्रियाय नमः। ॐ मरीचिमालिने नमः। ॐ सुमतये नमः। ॐ कृताभिख्यविशेषकाय नमः। ॐ शिष्टाचाराय नमः। ॐ शुभाचाराय नमः। ॐ स्वचाराचारतत्पराय नमः। ॐ मन्दाराय नमः। ॐ माठराय नमः। ॐ वेणवे नमः। ॐ क्षुधापाय नमः। ॐ क्ष्मापतये नमः। ॐ गुरवे नमः। ॐ सुविष्टाय नमः। ॐ विशिष्टात्मने नमः। ॐ विधेयाय नमः। ॐ ज्ञानशोभनाय नमः। ॐ महाश्वेताय नमः। ॐ प्रियाय नमः। ॐ ज्ञेयाय नमः। ॐ सामगाय नमः। ॐ मोक्षदायकाय नमः। ॐ सर्ववेदप्रगीतात्मने नमः। ॐ सर्ववेदलयाय नमः। ॐ महते नमः। ॐ वेदमूर्तये नमः। ॐ चतुर्वेदाय नमः। ॐ वेदभृते नमः। ॐ वेदपारगाय नमः। ॐ क्रियावते नमः। ॐ असिताय नमः। ॐ जिष्णवे नमः। ॐ वरीयांसवे नमः। ॐ वरप्रदाय नमः। ॐ व्रतचारिणे नमः। ॐ व्रतधराय नमः। ॐ लोकबन्धवे नमः। ॐ अलङ्कृताय नमः। ॐ अलङ्काराक्षराय नमः। ॐ वेद्याय नमः। ॐ विद्यावते नमः। ॐ विदिताशयाय नमः। ॐ आकाराय नमः। ॐ भूषणाय नमः। ॐ भूष्याय नमः। ॐ भूष्णवे नमः। ॐ भुवनपूजिताय नमः। ॐ चक्रपाणये नमः। ॐ ध्वजधराय नमः। ॐ सुरेशाय नमः। ॐ लोकवत्सलाय नमः। ॐ वाङ्विपतये नमः। ॐ महाबाहवे नमः। ॐ प्रकृतये नमः। ॐ विकृतये नमः। ॐ गुणाय नमः। ॐ अन्धकारापहाय नमः। ॐ श्रेष्ठाय नमः। ॐ युगावर्ताय नमः। ॐ युगादिकृते नमः। ॐ अप्रमेयाय नमः। ॐ सदायोगिने नमः। ॐ निरहङ्काराय नमः। ॐ ईश्वराय नमः। ॐ शुभप्रदाय नमः। ॐ शुभाय नमः। ॐ शास्त्रे नमः। ॐ शुभकर्मणे नमः। ॐ शुभप्रदाय नमः। ॐ सत्यवते नमः। ॐ श्रुतिमते नमः। ॐ उच्छेर्णकाराय नमः। ॐ वृद्धिदाय नमः। ॐ अनलाय नमः। ॐ बलभृते नमः। ॐ बलदाय नमः। ॐ बन्धवे नमः। ॐ मतिमते नमः। ॐ बलिनां वराय नमः। ॐ अनङ्गाय नमः। ॐ नागराजेन्द्राय नमः। ॐ पद्मयोनये नमः। ॐ गणेश्वराय नमः। ॐ संवत्सराय नमः। ॐ ऋतवे नमः। ॐ नेत्रे नमः। ॐ कालचक्रप्रवर्तकाय नमः। ॐ पद्मेक्षणाय नमः। ॐ पद्मयोनये नमः। ॐ प्रभावते नमः। ॐ अमराय नमः। ॐ प्रभवे नमः। ॐ सुमूर्तये नमः। ॐ सुमतये नमः। ॐ सोमाय नमः। ॐ गोविन्दाय नमः। ॐ जगदादिजाय नमः। ॐ पीतवाससे नमः। ॐ कृष्णवाससे नमः। ॐ दिग्वाससे नमः। ॐ इन्द्रियातिगाय नमः। ॐ अतीन्द्रियाय नमः। ॐ अनेकरूपाय नमः। ॐ स्कन्दाय नमः। ॐ परपुरञ्जयाय नमः। ॐ शक्तिमते नमः। ॐ जलदृगे नमः। ॐ भास्वते नमः। ॐ मोक्षहेतवे नमः। ॐ अयोनिजाय नमः। ॐ सर्वदर्शिने नमः। ॐ जितादर्शाय नमः। ॐ दुःस्वप्नाशुभनाशनाय नमः। ॐ माङ्गल्यकर्त्रे नमः। ॐ तरणये नमः। ॐ वेगवते नमः। ॐ कस्मलापहाय नमः। ॐ स्पष्टाक्षराय नमः। ॐ महामन्त्राय नमः। ॐ विशाखाय नमः। ॐ यजनप्रियाय नमः। ॐ विश्वकर्मणे नमः। ॐ महाशक्तये नमः। ॐ द्युतये नमः। ॐ ईशाय नमः। ॐ विहङ्गमाय नमः। ॐ विचक्षणाय नमः। ॐ दक्षाय नमः। ॐ इन्द्राय नमः। ॐ प्रत्यूषाय नमः। ॐ प्रियदर्शनाय नमः। ॐ अखिन्नाय नमः। ॐ वेदनिलयाय नमः। ॐ वेदविदे नमः। ॐ विदिताशयाय नमः। ॐ प्रभाकराय नमः। ॐ जितरिपवे नमः। ॐ सुजनाय नमः। ॐ अरुणसारथये नमः। ॐ कुनासिने नमः। ॐ सुरताय नमः। ॐ स्कन्दाय नमः। ॐ महिताय नमः। ॐ अभिमताय नमः। ॐ गुरवे नमः। ॐ ग्रहराजाय नमः। ॐ ग्रहपतये नमः। ॐ ग्रहनक्षत्रमण्डलाय नमः। ॐ भास्कराय नमः। ॐ सततानन्दाय नमः। ॐ नन्दनाय नमः। ॐ नरवाहनाय नमः। ॐ मङ्गलाय नमः। ॐ मङ्गलवते नमः। ॐ माङ्गल्याय नमः। ॐ मङ्गलावहाय नमः। ॐ माङ्गल्यचारुचरिताय नमः। ॐ शीर्णाय नमः। ॐ सर्वव्रताय नमः। ॐ व्रतिने नमः। ॐ चतुर्मुखाय नमः। ॐ पद्ममालिने नमः। ॐ पूतात्मने नमः। ॐ प्रणतार्तिघ्ने नमः। ॐ अकिञ्चनाय नमः। ॐ सतामीशाय नमः। ॐ निर्गुणाय नमः। ॐ गुणवते नमः। ॐ शुचये नमः। ॐ सम्पूर्णाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ विधेयाय नमः। ॐ योगतत्पराय नमः। ॐ सहस्रांसवे नमः। ॐ क्रतुमतये नमः। ॐ सर्वज्ञाय नमः। ॐ सुमतये नमः। ॐ सुवाचे नमः। ॐ सुवाहनाय नमः। ॐ माल्यदाम्ने नमः। ॐ कृताहाराय नमः। ॐ हरिप्रियाय नमः। ॐ ब्रह्मणे नमः। ॐ प्रचेतसे नमः। ॐ प्रथिताय नमः। ॐ प्रयतात्मने नमः। ॐ स्थिरात्मकाय नमः। ॐ शतविन्दवे नमः। ॐ शतमुखाय नमः। ॐ गरीयसे नमः। ॐ अनलप्रभाय नमः। ॐ धीराय नमः। ॐ महत्तराय नमः। ॐ विप्राय नमः। ॐ पुराणपुरुषोत्तमाय नमः। ॐ विद्याराजाधिराजाय नमः। ॐ विद्यावते नमः। ॐ भूतिदाय नमः। ॐ स्थिताय नमः। ॐ अनिर्देश्य वपुषे नमः। ॐ श्रीमते नमः। ॐ विपाप्मने नमः। ॐ बहुमङ्गलाय नमः। ॐ स्वस्तिताय नमः। ॐ सुरधाय नमः। ॐ स्वर्णाय नमः। ॐ मोक्षदाय नमः। ॐ बलिकेतनाय नमः। ॐ निर्द्वन्द्वाय नमः। ॐ द्वन्द्वघ्ने नमः। ॐ स्वर्गाय नमः। ॐ सर्वगाय नमः। ॐ सम्प्रकाशकाय नमः। ॐ दयाळवे नमः। ॐ सूक्ष्मधिये नमः। ॐ क्षान्तये नमः। ॐ क्षेमाक्षेमस्थितिप्रियाय नमः। ॐ भूधराय नमः। ॐ भूपतये नमः। ॐ वक्त्रे नमः। ॐ पवित्रात्मने नमः। ॐ त्रिलोचनाय नमः। ॐ महावराहाय नमः। ॐ प्रियकृते नमः। ॐ दात्रे नमः। ॐ भोक्त्रे नमः। ॐ अभयप्रदाय नमः। ॐ चक्रवर्तिने नमः। ॐ धृतिकराय नमः। ॐ सम्पूर्णाय नमः। ॐ महेश्वराय नमः। ॐ चतुर्वेदधराय नमः। ॐ अचिन्त्याय नमः। ॐ विनिन्द्याय नमः। ॐ विविधासनाय नमः। ॐ विचित्ररथाय नमः। ॐ एकाकिने नमः। ॐ सप्तसप्तये नमः। ॐ परात्पराय नमः। ॐ सर्वोदधिस्थितिकराय नमः। ॐ स्थितिस्थेयाय नमः। ॐ स्थितिप्रियाय नमः। ॐ निष्कलाय नमः। ॐ पुष्कलाय नमः। ॐ विभवे नमः। ॐ वसुमते नमः। ॐ वासवप्रियाय नमः। ॐ पशुमते नमः। ॐ वासवस्वामिने नमः। ॐ वसुधाम्ने नमः। ॐ वसुप्रदाय नमः। ॐ बलवते नमः। ॐ ज्ञानवते नमः। ॐ तत्त्वाय नमः। ॐ ओङ्काराय नमः। ॐ त्रिषु संस्थिताय नमः। ॐ सङ्कल्पयोनये नमः। ॐ दिनकृते नमः। ॐ भगवते नमः। ॐ कारणापहाय नमः। ॐ नीलकण्ठाय नमः। ॐ धनाध्यक्षाय नमः। ॐ चतुर्वेदप्रियंवदाय नमः। ॐ वषट्काराय नमः। ॐ उद्गात्रे नमः। ॐ होत्रे नमः। ॐ स्वाहाकाराय नमः। ॐ हुताहुतये नमः। ॐ जनार्दनाय नमः। ॐ जनानन्दाय नमः। ॐ नराय नमः। ॐ नारायणाय नमः। ॐ अम्बुदाय नमः। ॐ सन्देहनाशनाय नमः। ॐ वायवे नमः। ॐ धन्विने नमः। ॐ सुरनमस्कृताय नमः। ॐ विग्रहिणे नमः। ॐ विमलाय नमः। ॐ विन्दवे नमः। ॐ विशोकाय नमः। ॐ विमलद्युतये नमः। ॐ द्युतिमते नमः। ॐ द्योतनाय नमः। ॐ विद्युते नमः। ॐ विद्यावते नमः। ॐ विदिताय नमः। ॐ बलिने नमः। ॐ घर्मदाय नमः। ॐ हिमदाय नमः। ॐ हासाय नमः। ॐ कृष्णवर्त्मने नमः। ॐ सुताजिताय नमः। ॐ सावित्रीभाविताय नमः। ॐ राज्ञे नमः। ॐ विश्वामित्राय नमः। ॐ घृणये नमः। ॐ विराजे नमः। ॐ सुप्तार्चिषे नमः। ॐ सप्ततुरगाय नमः। ॐ सप्तलोकनमस्कृताय नमः। ॐ सम्पूर्णाय नमः। ॐ जगन्नाथाय नमः। ॐ सुमनसे नमः। ॐ शोभनप्रियाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वकृते नमः। ॐ सृष्टये नमः। ॐ सप्तिमते नमः। ॐ सप्तमीप्रियाय नमः। ॐ समेधसे नमः। ॐ मेधिकाय नमः। ॐ मेध्याय नमः। ॐ मेधाविने नमः। ॐ मधुसूदनाय नमः। ॐ अङ्गिरःपतये नमः। ॐ कालज्ञाय नमः। ॐ धूमकेतवे नमः। ॐ सुकेतनाय नमः। ॐ सुखिने नमः। ॐ सुखप्रदाय नमः। ॐ सौख्याय नमः। ॐ कान्तये नमः। ॐ कान्तिप्रियाय नमः। ॐ मुनये नमः। ॐ सन्तापनाय नमः। ॐ सन्तपनाय नमः। ॐ आतपाय नमः। ॐ तपसाम्पतये नमः। ॐ उमापतये नमः। ॐ सहस्रांसवे नमः। ॐ प्रियकारिणे नमः। ॐ प्रियङ्कराय नमः। ॐ प्रीतये नमः। ॐ विमन्यवे नमः। ॐ अम्भोत्थाय नमः। ॐ खञ्जनाय नमः। ॐ जगताम्पतये नमः। ॐ जगत्पित्रे नमः। ॐ प्रीतमनसे नमः। ॐ सर्वाय नमः। ॐ खर्वाय नमः। ॐ गुहाय नमः। ॐ अचलाय नमः। ॐ सर्वगाय नमः। ॐ जगदानन्दाय नमः। ॐ जगन्नेत्रे नमः। ॐ सुरारिघ्ने नमः। ॐ श्रेयसे नमः। ॐ श्रेयस्कराय नमः। ॐ जायसे नमः। ॐ महते नमः। ॐ उत्तमाय नमः। ॐ उद्भवाय नमः। ॐ उत्तमाय नमः। ॐ मेरुमेयाय नमः। ॐ धरणाय नमः। ॐ धरणीधराय नमः। ॐ धराध्यक्षाय नमः। ॐ धर्मराजाय नमः। ॐ धर्माधर्मप्रवर्तकाय नमः। ॐ रथाध्यक्षाय नमः। ॐ रथगतये नमः। ॐ तरुणाय नमः। ॐ तनिताय नमः। ॐ अनलाय नमः। ॐ उत्तराय नमः। ॐ अनुत्तराय नमः। ॐ तापिने नमः। ॐ अवाक्पतये नमः। ॐ अपाम्पतये नमः। ॐ पुण्यसङ्कीर्तनाय नमः। ॐ पुण्याय नमः। ॐ हेतवे नमः। ॐ लोकत्रयाश्रयाय नमः। ॐ स्वर्भानवे नमः। ॐ विगतानन्दाय नमः। ॐ विशिष्टोत्कृष्टकर्मकृते नमः। ॐ व्याधिप्रणाशनाय नमः। ॐ क्षेमाय नमः। ॐ सूराय नमः। ॐ सर्वजिताम्बराय नमः। ॐ एकरथाय नमः। ॐ रथाधीशाय नमः। ॐ शनैश्चरस्य पित्रे नमः। ॐ वैवस्वतगुरवे नमः। ॐ ऋतवे नमः। ॐ धर्मनित्याय नमः। ॐ महाव्रताय नमः। ॐ प्रलम्बहारसञ्चारिणे नमः। ॐ प्रद्योताय नमः। ॐ द्योतितानलाय नमः। ॐ सन्तापहृते नमः। ॐ परस्मै नमः। ॐ मन्त्राय नमः। ॐ मन्त्रमूर्तये नमः। ॐ महाबलाय नमः। ॐ श्रेष्ठात्मने नमः। ॐ सुप्रियाय नमः। ॐ शम्भवे नमः। ॐ मरुतामीश्वरेश्वराय नमः। ॐ संसारगतिविच्छेत्रे नमः। ॐ संसारार्णवतारकाय नमः। ॐ सप्तजिह्वाय नमः। ॐ सहस्रार्चिषे नमः। ॐ रत्नगर्भाय नमः। ॐ अपराजिताय नमः। ॐ धर्मकेतवे नमः। ॐ अमेयात्मने नमः। ॐ धर्माधर्मवरप्रदाय नमः। ॐ लोकसाक्षिणे नमः। ॐ लोकगुरवे नमः। ॐ लोकेशाय नमः। ॐ चण्डवाहनाय नमः। ॐ धर्मयूपाय नमः। ॐ यूपवृक्षाय नमः। ॐ धनुष्पाणये नमः। ॐ धनुर्धराय नमः। ॐ पिनाकधृते नमः। ॐ महोत्साहाय नमः। ॐ महामायाय नमः। ॐ महासनाय नमः। ॐ वीराय नमः। ॐ शक्तिमतां श्रेष्ठाय नमः। ॐ सर्वशस्त्रभृतां वराय नमः। ॐ ज्ञानगम्याय नमः। ॐ दुराराध्याय नमः। ॐ लोहिताङ्गाय नमः। ॐ विवर्धनाय नमः। ॐ खगाय नमः। ॐ अन्धाय नमः। ॐ धर्मदाय नमः। ॐ नित्याय नमः। ॐ धर्मकृते नमः। ॐ चित्रविक्रमाय नमः। ॐ भगवते नमः। ॐ आत्मवते नमः। ॐ मन्त्राय नमः। ॐ त्र्यक्षराय नमः। ॐ नीललोहिताय नमः। ॐ एकाय नमः। ॐ अनेकाय नमः। ॐ त्रयिणे नमः। ॐ कालाय नमः। ॐ सवित्रे नमः। ॐ समितिञ्जयाय नमः। ॐ सारङ्गधन्वने नमः। ॐ अनलाय नमः। ॐ भीमाय नमः। ॐ सर्वप्रहरणायुधाय नमः। ॐ सुकर्मणे नमः। ॐ परमेष्ठिने नमः। ॐ नाकपालिने नमः। ॐ दिविस्थिताय नमः। ॐ वदान्याय नमः। ॐ वासुकये नमः। ॐ वैद्याय नमः। ॐ आत्रेयाय नमः। ॐ पराक्रमाय नमः। ॐ द्वापराय नमः। ॐ परमोदाराय नमः। ॐ परमाय नमः। ॐ ब्रह्मचर्यवते नमः। ॐ उदीच्यवेशाय नमः। ॐ मुकुटिने नमः। ॐ पद्महस्ताय नमः। ॐ हिमांशुभृते नमः। ॐ सिताय नमः। ॐ प्रसन्नवदनाय नमः। ॐ पद्मोदरनिभाननाय नमः। ॐ सायं दिवादिव्यवपुषे नमः। ॐ अनिर्देश्याय नमः। ॐ महालयाय नमः। ॐ महारथाय नमः। ॐ महते नमः। ॐ ईशाय नमः। ॐ शेषाय नमः। ॐ सत्वरजस्तमसे नमः। ॐ धृतातपत्रप्रतिमाय नमः। ॐ विमर्शिणे नमः। ॐ निर्णयाय नमः। ॐ स्थिताय नमः। ॐ अहिंसकाय नमः। ॐ शुद्धमतये नमः। ॐ अद्वितीयाय नमः। ॐ विवर्धनाय नमः। ॐ सर्वदाय नमः। ॐ धनदाय नमः। ॐ मोक्षाय नमः। ॐ विहारिणे नमः। ॐ बहुदायकाय नमः। ॐ चारुरात्रिहराय नमः। ॐ नाथाय नमः। ॐ भगवते नमः। ॐ सर्वगाय नमः। ॐ अव्ययाय नमः। ॐ मनोहरवपुषे नमः। ॐ शुभ्राय नमः। ॐ शोभनाय नमः। ॐ सुप्रभावनाय नमः। ॐ सुप्रभावाय नमः। ॐ सुप्रतापाय नमः। ॐ सुनेत्राय नमः। ॐ दिग्विदिक्पतये नमः। ॐ राङ्गीप्रियाय नमः। ॐ शब्दकराय नमः। ॐ ग्रहेशाय नमः। ॐ तिमिरापहाय नमः। ॐ सैंहिकेयरिपवे नमः। ॐ देवाय नमः। ॐ वरदाय नमः। ॐ वरनायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ महायोगिने नमः। ॐ योगीश्वरपतये नमः। ॐ अनादिरूपाय नमः। ॐ अदितिजाय नमः। ॐ रत्नकान्तये नमः। ॐ प्रभामयाय नमः। ॐ जगत्प्रदीपाय नमः। ॐ विस्तीर्णाय नमः। ॐ महाविस्तीर्णमण्डलाय नमः। ॐ एकचक्ररथाय नमः। ॐ स्वर्णरथाय नमः। ॐ स्वर्णशरीरधृषे नमः। ॐ निरालम्बाय नमः। ॐ गगनगाय नमः। ॐ धर्मकर्मप्रभावकृते नमः। ॐ धर्मात्मने नमः। ॐ कर्मणां साक्षिणे नमः। ॐ प्रत्यक्षाय नमः। ॐ परमेश्वराय नमः। ॐ मेरुसेविने नमः। ॐ सुमेधाविने नमः। ॐ मेरुरक्षाकराय नमः। ॐ महते नमः। ॐ आधारभूताय नमः। ॐ रतिमते नमः। ॐ धनधान्यकृते नमः। ॐ पापसन्तापहर्त्रे नमः। ॐ मनोवाञ्छितदायकाय नमः। ॐ रोगहर्त्रे नमः। ॐ राज्यदायिने नमः। ॐ रमणीयगुणाय नमः। ॐ अनृणिने नमः। ॐ कालत्रयानन्तरूपाय नमः। ॐ मुनिवृन्दनमस्कृताय नमः। ॐ सन्ध्यारागकराय नमः। ॐ सिद्धाय नमः। ॐ सन्ध्यावन्दनवन्दिताय नमः। ॐ साम्राज्यदाननिरताय नमः। ॐ समाराधनतोषवते नमः। ॐ भक्तदुःखक्षयकराय नमः। ॐ भवसागरतारकाय नमः। ॐ भयापहर्त्रे नमः। ॐ भगवते नमः। ॐ अप्रमेयपराक्रमाय नमः। ॐ मनुस्वामिने नमः। ॐ मनुपतये नमः। ॐ मान्याय नमः। ॐ मन्वन्तराधिपाय नमः। ॐ श्रीसूर्यनारायणाय नमः। इति श्रीसूर्यसहस्रनामावलिः। आदित्यहृदयम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यमक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्या ह्यस्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्डांशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे। नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। येषु सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति आदित्यहृदयम्। श्री आदित्यकवचम्। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, आदित्यो देवता, श्रीं बीजं, नीं शक्तिः, सूं कीलकं। मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्धूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचितसर्वाभरणभूषितं सप्तास्वरधवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा। अथ कवचं। गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुती पातु दिवाकरः। घ्राणं पातु सदा भानुः मुखं पातु सदा रविः। जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसु। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। करावब्जकरः पातु हृदयं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सक्थिनी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषां पतिः। पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यम् अभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। आदित्यमण्डलस्तुतिः। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्धूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। इति श्री आदित्यकवचम्। श्री आदित्यद्वादशनामस्तोत्रम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिः द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं। सर्वतीर्थकरं चैव सर्वकामफलप्रदं। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः। सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। इति श्री आदित्यद्वादशनामस्तोत्रम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।